तस्य सोमवंशस्य ययातेर्नहुषस्य च दक्ष्यन्तेर्भरतस्यापि शन्तनोस्तत्सुतस्य च याते ज्येष्ठपुत्रस्य यदोर्वंशोऽनुकीर्तितः। यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म ततो वृद्धिश्च गोकुले। तस्य कर्माण्यपाराणि कीर्तितान्यसुरद्विषः पूतनासुभयः पानं चकटोच्चाटनं शिशोः तृणावर्त्यस्य निष्पेषस्तथैव भगवत्सयोः धेनुकस्य सह भ्रातुः प्रलम्बस्य च संशयः गोपानां च परित्राणं दावाग्नेः परिसर्पदः दमनं काळीयस्याहेर्महाहेर्नन्दमोक्षणम् व्रतचर्या तु कन्यानां यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुतापनं गोवर्धनोद्धारणं च शक्रस्य सुरभेरध यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धेर्वधोरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः।